नमस्कार साथियों, स्वागत है आप सबका सरल संस्कृत संभाषण इस यूट्यूब चैनल पे। पहली बार आप इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे। प्रिय मित्राणि, स्वागतमस्ति भवतां भवतीनां च संस्कृत वार्ताः करोतु। सम्प्रति वार्ताः श्रूयन्ताम्। भारत प्रधानिनं संदेशः नवदेहली श्रावण पूर्णिमा विश्व संस्कृत दिनं निमित्तीकृत्य भारतस्य प्रधानी नरेंद्र मोदी संदेशं प्रादात्। एषा भाषा प्राचीना चेदपि आधुनिकी यस्यां गहनं तत्त्वज्ञानम् अस्ति, तरुणं काव्यमपि अस्ति, या सरलतया अभ्यासयोग्या परं श्रेष्ठदर्शनयुक्ता च, तां संस्कृतभाषाम् अधिकाधिकं जनाः पठेयुः। सर्वेभ्यः संस्कृतदिवसस्य शुभाशयाः इति स्वअन्तर्जाल एक्स माध्यमे प्रधानी शुभाशंसनम् असूचयत्। वैद्य सुरक्षायै कार्यदलं नवदेहली समस्त देशस्य मनः प्रक्षेपकारिणी घटना कोलकातायाम् अघटित। एतद् विषये सर्वोच्च न्यायालयः तीव्रं विषादं व्यक्तीकृत्य पश्चिम बंगाल सर्वकारम् अतर्जयत्। वैद्यकीय कर्मकराणां सुरक्षायै 10 सदस्यानां राष्ट्रियं कार्यदलम् अनिर्मात्। वैद्यानां सुरक्षा कल्याणं राष्ट्रीय हितासक्ति विचार इति सर्वोच्च न्यायालयः अभिप्रेत। वैद्यानां भद्रतां सुरक्षतां च दृढीकरणदृष्ट्या शिष्टाचार रूपेण दायित्वं कार्यदलाय अर्पयत्। एतत् कार्यं 3 सप्ताहाभ्यन्तरे मध्यान्तर्वृत्तं मासद्वये सम्पूर्णवृत्तम् अर्पयेत् इति स्पष्ट्यकरोत्। सांस्थिक सुरक्षता नियमानाम् अभावः गंभीरातंकस्य विषयः इति CJI VDY चंद्रचूड़ नेतृत्वे अकथयत्। श्रोतारः, अग्रिमं वार्तां शृणुमः। BSNL जी सेवा 4G सेवा अक्टोबर मासे नवदेहली देशे टेलिकायां क्षेत्रम् एतावता 4G अनन्तरं 6G कार्यस्य आरब्धं कृतवत् चेत् सर्वकारीयस्वाम्यस्य BSNL स्वस्य 4G अन्तर्जाल सेवाम् अक्टोबर मासे आरप्स्यते इति निरीक्षा वर्तते। तदर्थं प्रायशः परीक्षाः प्रयोगान् च BSNL समापयत्। सर्व परीक्षास्त्वपि फलितं समाधानकरं वर्तते इति अधिकारिणो असूचयन्। 4G कार्यान्तम् आराष्ट्रं 25,000 अधिक गोपुराणि निर्मितानि। ग्राहकेभ्यः BSNL 4G सिम वितरणं कुर्वन् वर्तते। एतन्मध्ये 24,200 वर्षपर्यन्तं BSNL 2.8 कोटि ग्राहकैः वियुक्ता वर्तते। श्रोतारः, अग्रे सरामः। भारत सीमतः प्रेषयन्तु। ढाका बांग्लादेशस्य पूर्व प्रधानिनीं शेख हसीनां विचारणार्थं भारतात् बांग्लादेशं प्रति सीमतः निष्कासनं कुर्वन्तु इति बांग्लादेशस्य राष्ट्रियपक्षस्य कार्यदर्शी मिर्जा फखरुल इस्लाम आलमगीर असूचयत्। उद्योग आरक्षण विषय बृहन् भूत्वा प्रधानिनी आगस्ट 5 दिनाङ्के स्वस्थानाय त्यागपत्रं दत्त्वा भारते अवसत्। अतः तां बंगलां प्रेषयितुं विज्ञप्तिः अकारि। प्रिय श्रोतारः, नूतनवार्तां पुनः वयं शृणुमः। राष्ट्रीय स्वयं सेवक संघेन वार्षिक गोष्ठे नवदेहली राष्ट्रीय स्वयं सेवक संघः तस्य अंग संस्था भाजपक्षः एतेषां वार्षिकी भारतीय समन्वय गोष्ठी केरलस्य पालक्काड मध्ये अगस्त 31 सितंबर 1-2 इति एतेषु दिनाङ्केषु प्रचलिष्यति। RSS मुख्यस्थ मोहन भागवत, प्रधान कार्यदर्शी दत्तात्रेय भूसवाले, षट् प्रधान कार्यदर्शिनः अन्ये ज्येष्ठाः सभायाम् उपस्थास्यन्ति। RSS सम्पृक्तानां 32 संस्थानां मुख्याः गोष्ठ्यां भागं ग्रहीष्यन्ति। राष्ट्रीय हितासक्तेः सद्यकालीन प्रमुख घटना सामाजिक परिवर्तनस्य विविध विषयाः अत्र चर्चापथम् आयान्ति। प्रिय मित्राणि, पठामः पुनः नूतनवार्ता।
श्रावण पूर्णिमा आचरिता नेपाल देशे हिंदू बौद्ध धर्मीयाः जनाः सोमवासरे अगस्ट मासस्य ऊनविंशे दिनाङ्के श्रावण पूर्णिमा पर्व आचरन्। अस्य पर्वणः ऋषिपूर्णिमा इति अपि अस्ति अपरं नामधेयम्। नेपाल दिनदर्शिन्याः अनुसारेण श्रावण पूर्णिमायां जनाः पर्व आचरन्ति। जनाः अस्मिन् पर्वणि नद्यां सरसि वा स्नान्ति। तदनु जनै नामकं पवित्र कार्पास सूत्रं देहे धरन्ति। जनौ नामकं पर्वदिने जनौ सूत्रधारणेन पुरातनस्य विसर्जनेन च जीवात्मा दुष्टशक्तिभिः संरक्ष्यते इति जनाः विश्वसन्ति। एवमेव एतद्दिने सप्तर्षि नाम्ना प्रख्यातेभ्यः सप्तभ्यः साधुभ्यः जलतर्पणं यच्छन्ति। काठमांडू गह्वरे जनै पूर्णिमा पर्वणि नेवाराक्ष्य समुदाय क्वाटी नामक खाद्य निर्माण द्वारा पर्व आचरति। नवभिः शाकैः संयुक्तं संयुतं मयं खाद्यम् एव क्वाटी नामक खाद्यं भवति। नेपालस्य समुदायः नेपालस्य तैरे समुदायः सोमवासरे रक्षाबंधन पर्वाचरत्। सोदर्यः सोदराणां हस्ते रक्षा सूत्रम अबध्नन्। एवमेव काठमांडू गह्वरे भक्ताः पवित्र धार्मिक स्थलेषु धार्मिक क्रियाः अकुर्वन्। मे प्रिय मित्राणि संस्कृत बंधवः संस्कृत समुपासकाः पठामः नूतन वार्ताम् अग्रिमम् आक्षेप पत्रं समर्पितम्। ढाका बांग्लादेशस्य पदच्युत प्रधानिन्या शेख हसीनाया सह भूतपूर्व सचिवस्य उबैदुल कादरस्य रशीद खानस्य हसनुल हुकस्य च इत्यादीनां 27 जनानां विरोधे सोमवासरे अन्ताराष्ट्रीय न्यायमण्डल्यां नरमेधस्य मानवीयतायाः विरोधे कार्यकरणस्य च आरोपे आक्षेपपत्रं पञ्जीकृतं वर्तते। एक हसीना प्रेष्यतां ढाका बांग्लादेशस्य न्यायालये विचारणाय पलायिता शेख हसीना शीघ्रं प्रेष्यताम् इति मिर्जा फखरुल इस्लाम आलमगीर साग्रहं प्रयाचनाम् अकरोत्। स्वदेशतः पलायिता शेख हसीना भारतदेशे वर्तते। सा न्यायप्रक्रियायै बांग्लादेशेन अपेक्षिता। शेख हसीनां विरुध्य बांग्लादेशे प्रवृत्ते हिंसाचारे षट्संख्याः नागरिकाः 44 रक्षक भटाश्च मृता इति ज्ञायते। स्थलान्तरणक्रमः अनुवर्तते। मास्को उक्रेन देशेन सह युद्धस्य प्रवर्तमानत्वात् कुर्स्काक्ष प्रदेशस्य नवसु सीम समीपमण्डलेषु वास्तव्याः 20,000-लक्षात् अपि अधिकाः जनाः स्थलान्तरम् अनियन्त इति रष्या देशः अवदत्। उक्रेन देशस्य आक्रमणकारी व्यवहारात् नागरिकाणां रक्षणाय स्थलान्तरणक्रमः त्वयकारी। अन्यत्र उक्रेन देशः अपि रष्या देशस्य आक्रमणात् रक्षणाय प्रमुखनगरात् पोक्रोस्काख्यात् जनान् सुरक्षितप्रदेशं प्रति अनयत्। नगरम् इदम् उक्रेन देशस्य प्रमुखं रक्षणात्मकं भद्रदुर्गम् अस्ति। परम् अत्र रष्या देशस्य सैनिकाः महतावेगेन प्रविशन्तः सन्ति। अतः तत्रत्याः जनाः शीघ्रातिशीघ्रं स्वप्रदेशान् विहाय परत्र गच्छेयुः इति अवादेत्। प्रिय संस्कृत मित्राणि सम्प्रति वार्ताः सर्वाः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह। तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु भारतम्।